एतावत् प्रथमे अध्याये पुनः एकवारं किञ्चित् पुनः स्मारणं कृत्वा अग्रे गच्छामः। प्रथमे अध्याये अर्जुनस्य विषादः सम्भ्रमः तस्य उत्तरं दातुं द्वितीयः अध्यायः। द्वितीये अध्याये प्रथमं साङ्ख्यबुद्धि इत्युक्ते आत्मतत्त्वं किमिति विषये उक्त्वा अनन्तरं किञ्चित् अर्जुनस्य यः धर्मः अस्ति स्वधर्मः नियतं कर्म तस्य विषये उक्त्वा अनन्तरं कर्मणः पृष्ठतः बुद्धिः युक्ता कथं करणीया स्थिरा करणीया समकरणीया तेन कर्म करणीयम् इति उक्त्वा द्वितीय अध्यायस्य समापनम् अभवत्। तृतीय अध्याये पुनः बुद्धिः यदि महत्त्वपूर्णा अस्ति तदर्थं बुद्धि युक्ता करिष्यामि, किन्तु तद् कर्म करणीयमेव इति कथं तस्य विषये तृतीय अध्याये कर्मयोगः अस्ति। तत्र कर्म तु प्रत्येकं जनेन करणीयमेव। करणीयं वा तत्र कर्मणा विना जीवितुमपि न शक्यते, जीवनमपि न शक्यम्। अतः कर्म तु अत्यावश्यकमेव अस्ति इति उक्त्वा कर्म कथं करणीयम् इति विषये अनन्तरं वदति। कर्म कथं करणीयं येन तत् कर्मणः किमर्थं तर्हि अर्जुनस्य प्रश्नः भवति चतुर्थे अध्याये कर्म तु करणीयमेव इति योग्यं, किन्तु तेन बन्धनं तु भविष्यति। तर्हि कर्मबन्धनं यदि भवति तर्हि तेन मोक्षप्राप्तिः तु न भविष्यति। अतः मोक्षप्राप्त्यर्थं यद्यपि कर्म करणीयं तथापि तस् कर्मणः बन्धनं कथं न भवेत् इति विषये भगवान् अनन्तरं वदति। कर्म यदि अकर्म भवति तर्हि तस्य बन्धनं न भवति। अकर्म कदा भवति? यदि यत् नियतं कर्म अस्ति तत् कर्म निष्कामकर्म फलाशां त्यक्त्वा यदा कोऽपि करोति तर्हि तेन तस्य कर्मणः बन्धनं न भवति। यानि कर्माणि क्रियन्ते तानि सर्वाणि क्रियामणि। अरे किम् अभवत्? तत्र समस्या अस्ति वा इति। मीटिंग विल एंड इन 10 मिनिट्स इति आगतं। तस्य विषये किञ्चित् द्रष्टव्यं वा? यदि एतद् गच्छति तर्हि अनन्तरं वयं पुनः एकवारम् अत्र एव आगच्छामः। अत्र समस्या अस्ति इति अहं मन्ये। अहम् एकवारं दूरध्वनिं कृत्वा पृच्छामि। इदानीं तत्र आगतं। किमर्थम् एषा सूचना आगता? अन्यथा वयं एकवारं पुनः जूम् मध्ये अत्रैव आगच्छामः। अनन्तरं यदा ब्रेक् भवति तर्हि पुनः पुनः आगन्तव्यं भविष्यति। तर्हि एकवारम् अहं पृच्छामि। न उन्नयति। अस्तु, भवतु, पश्यामः। यदि एतस्य खण्डनं भविष्यति तर्हि पुनः एकवारम् अत्र एव आगच्छामः इति प्रथममेव वदामि। अस्तु, तर्हि तर्हि एतत्तु कर्मणः अकर्म कर्तुं तेन कथं करणीयं तर्हि येन ज्ञानं यदा भवति। हरि ओम्। अत्र समस्या आगता। एतत् इदानीं वर्गः प्रचलन् अस्ति वर्गः।
तत्र झूम् मध्ये आगतं दशनिमेषाभ्यन्तरे तत् समाप्तं भविष्यति इति तर्हि तत्र किम् अभवत् झूम् धारायाः कृते पश्यतु हा पश्यतु न इदानीं न न भवान् करोति वा इति न अहं मन्ये तेषां किं मूल्यं यदस्ति सब्स्क्रिप्षन् तस्य विषये चिन्ता अस्ति वा इति तद् द्रष्टव्यं पश्यतु अथवा किं करणीयम् अस्तु तर्हि ज्ञानेन तद् ज्ञानम् आवश्यकं भगवतः ज्ञानम् आवश्यकं पूर्णज्ञानं यदि ज्ञानं भवति तर्हि ज्ञानोत्तरं भक्त्या यद्यत् कर्म क्रियते तस्य बन्धनं न भवति तर्हि ज्ञानमेव महत्त्वपूर्णं तर्हि पुनः चतुर्थे अध्याये तद् ज्ञानं महत्त्वपूर्णमस्ति तर्हि कर्मणः महत्त्वमेव नास्ति कर्मणः यदि नाशाय एव भवति तर्हि कर्मसन्न्यासः एव योग्यः वा इति प्रश्नः आगच्छति कर्मसन्न्यासः केचन जनाः वदन्ति कर्मसन्न्यासं स्वीकृत्य इत्युक्ते कर्मसन्न्यासः तु अशक्यः कोऽपि कर्तुं न शक्नोति किन्तु संसारे यदा वयं तिष्ठामः तर्हि संसारस्य कर्तव्यानि कर्माणि करणीयानि भवन्ति तर्हि संसारं त्यक्त्वा कषायवस्त्रं धारयित्वा वनं गत्वा सन्न्यासं स्वीकृत्य तिष्ठामः तर्हि तेन कर्मणा बन्धनं न भविष्यति इति विचिन्त्य जनाः सन्न्यासं स्वीकुर्वन्ति केचन जनाः संसारं त्यजन्ति कर्मसन्न्यासं कुर्वन्ति केचन जनाः संसारे एव तिष्ठन्ति तर्हि ये संसारे तिष्ठन्ति सर्वाणि कर्माणि कुर्वन्ति तेषां कृते मोक्षप्राप्तिः न भवति वा इति कथनमस्ति पञ्चमे अध्याये प्रश्नः तर्हि पञ्चमे अध्याये तस्य विषये वदति न तत्र भेदः एव नास्ति ये संसारं त्यक्त्वा वनं गच्छन्ति ते अपि कर्मसन्न्यासं कर्तुं तु न शक्नुवन्ति तेषां कृते अपि कर्मयोगः तु आवश्यकः एव पुनः ये संसारे स्थित्वा कर्म कुर्वन्ति तेषां कृते अपि सन्न्यासः तु अस्ति तेषां कृते यद्यपि कर्मणः सन्न्यासः नास्ति फलाशयाः सन्न्यासः तु अस्ति एव ते अपि फलाशां त्यक्त्वा कार्यं कुर्वन्ति अतः ते अपि सन्न्यासिनः एव तर्हि ये कर्मयोगिनः सन्ति ते सन्न्यासिनः अपि सन्ति एव तत्र भेदः एव नास्ति ये बालाः ते वदन्ति तत्र भेदः ये पण्डिताः ते तत्र न पश्यन्ति भेदः पुनः ये कर्मयोगिनः सन्ति येषां बुद्धिः स्थिरा अस्ति ज्ञानप्राप्तिः यहि कृता अस्ति तर्हि तेषां वर्तनं कथं भवति इति विषये पञ्चमे अध्याये अनन्तरं वर्णनमस्ति अनन्तरं तत्र अस्ति एतद् आवश्यकं किं तत्र बुद्धिः मनः चञ्चलमस्ति तेन ज्ञानप्राप्त्यर्थम् एतत्तु कथं शक्यते तर्हि तदर्थं मनसः नियन्त्रणं कथं करणीयम् इति विषये उपायं भगवान् षष्ठे अध्याये वदति योगः यः अस्ति तेन मार्गेण यदि वयम् अष्टाङ्गयोगम् अनुसरामः तेन युक्ताहार युक्तविहार एतत् युक्त निद्रा युक्ता जागृति एतेन सर्वं कृत्वा यमनियमस्य आचरणं कृत्वा ध्यानधारणा इति मार्गेण अपि मनसः स्थिरतां प्राप्तुं शक्नुमः मनसः तर्हि तदर्थम् एतत् सर्वं षष्ठे अध्याये वर्णनमस्ति किन्तु पुनः षष्ठे अध्याये एव अर्जुनस्य प्रश्नः भवति एतत्तु भवान् वदति योग्यं किन्तु तस्य कृते समयः अधिकः आवश्यकः एतस्मिन् जन्मनि एतत् सर्वं सिद्धं न भवति तर्हि किम् एतत् सर्वं व्यर्थं वा अग्रिमे जन्मनि पुनः प्रथमतः प्रारम्भः करणीयः वा पुनश्चार्यो तदा भगवान् वदति न तादृशं नास्ति यद्यत् इदानीं एकस्मिन् जन्मनि यद्यत् प्राप्तमस्ति तस्य रक्षणं तु भवति एव तर्हि तस्य रक्षणं कृत्वा अग्रे गत्वा प्रत्येकं जन्म
नूतनं जन्म यदा प्राप्यते तथा ततः अग्रे गच्छति, अग्रे गत्वा गत्वा बहूनां जन्मनाम् अन्ते पुनः तस्य ज्ञानप्राप्तिः भवति एव। ज्ञानेन तस्य सर्वाणि कर्माणि नश्यन्ति, तेन मोक्षप्राप्तिः भवति एव। तर्हि पुनः अन्ते 6 अध्याये वदति एतत् सर्वं तु अस्ति, तर्हि तदर्थं न केवलं ज्ञानी महत्त्वपूर्णः अपि ज्ञानं तु अत्यावश्यकमेव अस्ति, किन्तु तत्र ज्ञानं तु बुद्धिगम्य अस्ति, अतः तत्र भक्ति अपि महत्त्वपूर्णा अस्ति, श्रद्धा अपि महत्त्वपूर्णा अस्ति। यः श्रद्धया मम चिन्तनं करोति तस्य कृते सः भक्तः। तत्र इत्युक्ते ज्ञानं तु महत्त्वपूर्णम् अस्ति एव, किन्तु केवलं ज्ञानम् इति शुष्कमस्ति, तत्र माधुर्यम् आगच्छति यदा तत्र भक्ति अपि भवति, श्रद्धा अपि भवति। अतः श्रद्धावान् यः अस्ति सः परमः भक्तः इति मम मतम् इति 6 अध्याये उक्त्वा, तर्हि भगवतः ज्ञानम् इत्युक्ते किं, भगवतः स्वरूपम् इत्युक्ते किम् इति विषयः तु आगच्छति एव। ज्ञानमूलकं भक्तिप्रधानः कर्मयोगः आचरणीयः इति अत्र सर्वत्र उक्तमस्ति। तर्हि ज्ञानम् इत्युक्ते प्रथमं तु तत्र आवश्यकमस्ति, ज्ञानम् इत्युक्ते किम् इति द्रष्टव्यम्। तर्हि तदर्थं भगवान् 7मे अध्याये तस्य स्वरूपस्य विषये वदति। गीता भगिनी म्यूट् मध्ये, गीता भगिनी वागुळ्दै। तर्हि तस्य विषये भगवान् ज्ञानविज्ञानविषये इत्युक्ते ब्रह्मणः मूलस्वरूपं किं, ब्रह्म भगवान् इत्युक्ते एतस्य सृष्टेः निर्माणं कथं भवति, सृष्टिः का, अनन्तरं तत्र मूलतत्त्वं किं, सर्वत्र सृष्टिमध्ये